श्री गणेश अथर्वशीष। ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वखल्विदं ब्रह्मासि त्वं साक्षादासि नित्यं त्वं नृत्यं वच्मि त्वं सत्यं वच्मि अवतत्त्वमा अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुमाशिष्य अवपश्चातात् अवपुरस्तात् अवोत्तरतात् अवदक्षिणातात् अवचौतार्थात् अवधातार्थात् सर्वतोमा पाहि पाहि समन्तात् त्वं वाङ्मयस्ताचिन्मय तत्त्वानन्दस ब्रह्ममय त्वं सच्चिदानन्दद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वजगदिदं तत्त्वजायते सर्वजगदिदं तत्त्वनिष्ठति सर्वजगदिदं तै प्लयलेमेष्यति सर्वजगदिदं तै प्रत्येति त्वं भूमिरापो नीलो नभः त्वं चवारी वाक्पदानि त्वं गुणत्रयातीतः त्वं तस्यमत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारोऽसि नित्यं त्वं शक्तित्रयात्मक त्वं योगिनो ध्यायति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं त्वं रुद्रस्त्वं त्वं इन्द्रस्त्वं त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं भूर्भुवस्मरोम गणादिपूर्ण उच्चाराय वर्णादि तदनन्तरम् अनुस्वारपरतरम् अर्धेनुलीसितारेण रुद्व एकदन्तमनुस्वरूपम् आकारो पूर्वरूपं गकारो पूर्वरूपम् अकरो मध्यमरूपम् अनुस्वारपश्चात् बिन्दुतरूपं नादसहिता स्नेषा गणेशविद्या गणकऋषिः निःश्रुत्र गायत्री छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तचतुर्हस्त पाशकुशधारिणं रदचवरदहस्तभृङ्गिने मूषकध्वजनं रक्तलम्बोदरशूर्पकर्णकसं रक्तवाससं रक्तगन्धानुलिङ्गे रक्तपुष्पैः सुपूजितं भक्तानुकम्पितदेव जगदच्युतकारतम् आविर्भूत च सृष्टे प्रकृते पुरुषात् परं यवध्यायति यो नित्यं स योगी योगी नवर। नमः व्रतपतये नमः गणपतये नमः प्रथमपतये नमस्तेस्तु लम्बोदरकन्दाय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्री गणेश अथर्वशीष। ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वखल्विदं ब्रह्मासि त्वं साक्षादासि नित्यं त्वं नृत्यं वच्मि त्वं सत्यं वच्मि अवतत्त्वमा अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुमाशिष्य अवपश्चातात् अवपुरस्तात् अवोत्तरतात् अवदक्षिणातात् अवचौतार्थात् अवधातार्थात् सर्वतोमा पाहि पाहि समन्तात् त्वं वाङ्मयस्ताचिन्मय तत्त्वानन्दस ब्रह्ममय त्वं सच्चिदानन्दद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वजगदिदं तत्त्वजायते सर्वजगदिदं तत्त्वनिष्ठति सर्वजगदिदं तै प्लयलेमेष्यति सर्वजगदिदं तै प्रत्येति त्वं भूमिरापो नीलो नभः त्वं चवारी वाक्पदानि त्वं गुणत्रयातीतः त्वं तस्यमत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारोऽसि नित्यं त्वं शक्तित्रयात्मक त्वं योगिनो ध्यायति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं त्वं रुद्रस्त्वं त्वं इन्द्रस्त्वं त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं भूर्भुवस्मरोम गणादिपूर्ण उच्चाराय वर्णादि तदनन्तरम् अनुस्वारपरतरम् अर्धेनुलीसितारेण रुद्व एकदन्तमनुस्वरूपम् आकारो पूर्वरूपं गकारो पूर्वरूपम् अकरो मध्यमरूपम् अनुस्वारपश्चात् बिन्दुतरूपं नादसहिता स्नेषा गणेशविद्या गणकऋषिः निःश्रुत्र गायत्री छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तचतुर्हस्त
पाशकुशधारिणं रदचवरदहस्तभ्रिभिने मूषकध्वजनं रक्तलम्बोदरशूर्पकर्णकसं रक्तवाससं रक्तगन्धानुलिङ्गे रक्तपुष्पै सुपूजितं भक्तानुकम्पितदेव जगदच्युतकारतम् आविर्भूत च सृष्टे प्रकृते पुरुषात् परं यवध्यायति यो नित्यं स योगी योगीनवर नमः व्रतपतये नमः गणपतये नमः प्रथमपतये नमस्तेस्तु लंबोदरकंदाय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्री गणेश अथर्वशीष। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वखल्विदं ब्रह्मासि त्वं साक्षादासि नित्यं त्वं नृत्यं वच्मि त्वं सत्यं वच्मि अवतत्त्वमा अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुमाशिष्य अवपश्चातात् अवपुरस्तात् अवोत्तरतात् अवदक्षिणातात् अवचोतार्थात् अवधातार्थात् सर्वतोमा पाहि पाहि समन्तात् त्वां वाङ्मयस्ता चिन्मय तत्त्वानन्दस्य ब्रह्ममय त्वां सच्चिदानन्दद्वितीयोऽसि त्वां प्रत्यक्षं ब्रह्मासि त्वां ज्ञानमयो विज्ञानमयोऽसि सर्वजगदिदं तत्त्वजायते सर्वजगदिदं तत्त्वनिष्ठति सर्वजगदिदं तै लयमेष्यति सर्वजगदिदं तै प्रत्येति त्वां भूमिरापो नीलो नभः त्वां चवारि वाक्पदानि त्वां गुणत्रयातीतः त्वां तस्यमत्रयातीतः त्वां देहत्रयातीतः त्वां कालत्रयातीतः त्वां मूलाधारोऽसि नित्यं त्वां शक्तित्रयात्मक त्वां योगिनो ध्यायति नित्यं त्वां ब्रह्मा त्वां विष्णुस्त्वं त्वां रुद्रस्त्वं त्वां इन्द्रस्त्वं त्वां अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं भूर्भुवस्मरोम गणादिपूर्णोच्चाराय वर्णादि तदनन्तरम् अनुस्वारपरतरम् अर्धेनुलीसितारेण रुद्व एकदन्तमनुस्वरूपम् आकारो पूर्वरूपं गकारो पूर्वरूपम् अकरो मध्यमरूपम् अनुस्वारपश्चात् बिन्दुतरूपं नादसहिता स्नेषा गणेशविद्या गणकऋषिः निःश्रुतगायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तचतुर्हस्त पाशकुशधारिणं रदचवरदहस्तभ्रिभिने मूषकध्वजनं रक्तलम्बोदरशूर्पकर्णकसं रक्तवाससं रक्तगन्धानुलिङ्गे रक्तपुष्पै सुपूजितं भक्तानुकम्पितदेव जगदच्युतकारतम् आविर्भूत च सृष्टे प्रकृते पुरुषात् परं यवध्यायति यो नित्यं स योगी योगीनवर नमः व्रतपतये नमः गणपतये नमः प्रथमपतये नमस्तेस्तु लंबोदरकंदाय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः।